G20 शिखर सम्मेलने सहभागितां समाचरितुं वैश्विक नेतृणां नवदिल्ली आगमनं प्रवर्तमानम् संयुक्त राज्य अमेरिकायाः राष्ट्रपति जो बाइडेन इत्येतं समेत्य अनेक देशानां शीर्ष नेतारः नवदिल्लीं समायान्ति। G20 सम्मेलनाय सज्जिता दिल्ली आयोजन स्थले भारत मंडपम् इत्येतस्य भव्यतया सज्जता। राजधान्यां दिल्ल्यां स्थापिताः महात्मा गांधिनः चरखा इत्यस्य प्रारूपाः भैरव मार्गे स्थापिताः भारतीय संगीत वाद्ययंत्र प्रदर्शन पराः प्रतिमाः। G20 शिखर सम्मेलनं ध्यात्वा नवदिल्ल्यां यातायाते प्रतिबंधः प्रवर्तमानः। वस्तुवाही वाहनानां सितंबर मासस्य दशमं दिनांकं यावत् दिल्ल्यां प्रवेशः वर्जितः। अद्य प्रभृति दशम दिनांकं यावत् नवदिल्ली नियंत्रित क्षेत्रत्वेन घोषिता। G20 शिखर सम्मेलनाय डीडी न्यूज वाहिन्या कृतः विशेष प्रबंधः। सम्मेलनस्थलात् सकल सूचनाः प्रसारयिष्यन्ते वार्ताहराः। विश्वसनीय सूचनानां ज्ञानाय विश्लेषणाय प्रतिपलम् अवलोकयन्तु भवन्तः डीडी न्यूज वाहिनी। उत्तर प्रदेशस्य घोसी जनपदं समेत्य षड् राज्यानां सप्त विधानसभासनेषु आयोजितानां उपनिर्वाचनानां मतगणना अद्य प्रातः 8 वादनात् आरप्स्यते। तत्र स्थलेषु सुरक्षायाः सुदृढाः प्रबन्धाः प्रकल्पिताः सन्ति। क्रीडा वार्तायां रोहन बोपन्ना मैथ्यू एब्डन इत्येतयोः युगलं यूएस ओपन इत्येतस्याः प्रतियोगितायाः निर्णायक चक्रे प्रविष्टम्। उपांत्य चक्रीये द्वन्द्वे फ्रांस युगलं सारल्येन पराभूतवत्। अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। सकलमपि विश्वं G20 शिखर सम्मेलनं सोत्साहं प्रतीक्षमाणम् अस्ति। एतत् सम्मेलनम् अद्य प्रभृति नवदिल्ल्यां समारभते। अत्र विश्वस्य शीर्षस्तरीयाणां 20 देशानां नेतारः आर्थिक विकासेन सम्बद्धेषु प्रकरणेषु चर्चां समाचरिष्यन्ति। अत्रांतरे वैश्विक समारोहे सहभागितां समाचरितुं संयुक्त राज्य अमेरिकायाः राष्ट्रपतिं जो बाइडेन इत्येतं समेत्य अनेक देशानां राष्ट्राध्यक्षाः शासनाध्यक्षाः विश्वस्य G20 समूह देशानां शीर्षनेतारः च नवदिल्लीं समायान्ति। तत्रैव मॉरिशस देशस्य प्रधानमंत्री प्रविंद जगन्नाथः नाइजीरिया देशस्य राष्ट्रपतिः बोला अहमद तिनुबु इत्येषः राष्ट्रीय राजधानीं प्राप्तवन्तौ। ध्यानास्पदम् अस्ति यत् विश्वस्य नेतारः एतस्मिन् सम्मेलने खाद्योर्जा सुरक्षा स्वच्छोर्जा जलवायु संकट बहुआयामी विकास बैंकानां क्षमतासु विचारं करिष्यन्ति। संयुक्त राज्य अमेरिकायाः राष्ट्रपतिः जो बाइडेन इत्येषः भारते G20 इति शिखर सम्मेलने सहभागं करिष्यति। बाइडेन इत्येषः सम्मेलने सहभागं कर्तुं भारतं प्रति प्रस्थितः। सः अद्य सायं यावत् नवदिल्लीं प्राप्नुयात्। यथा जानन्ति भवन्तः यत् G20 इति शिखर सम्मेलने सहभागं कर्तुं अतिथीनां आगमनक्रमः अस्ति आरब्धः। अन्ताराष्ट्रिय मुद्रा कोषस्य निदेशकः क्रिस्टालिना जॉर्जीवा ह्यः नवदिल्लीं प्राप्तवती। दिल्ली विमानपत्तने तस्याः स्वागतम् अभवत्। G20 इति शिखर सम्मेलने भागग्रहणाय संयुक्त मैक्सिकन राज्ये मंत्रिपदासीना रिक्वेल बुएन रेस्ट्रो सांचेस इत्येषा अपि दिल्लीं सम्प्राप्तवती। अत्र विमानपत्तने तदीयमपि भव्य स्वागतम् अभवत्। G20 इति शिखर सम्मेलने सहभागं कर्तुं यूरोपीयायोगस्य अध्यक्षा उर्सुला वॉन डेर लेयेन इत्येषा अपि ह्यः दिल्लीं सम्प्राप्तवती। विमानपत्तने एतस्याः स्वागतं केन्द्रीयमंत्री अनुप्रिया पटेल वर्या कृतवती। G20 इति शिखर सम्मेलने रूस देशस्य राष्ट्रपतिः अथ चीन देशस्य राष्ट्रपतिः सम्मिलितः न भविष्यतः। एतस्मिन् विषये विदेश मंत्री डॉक्टर एस जयशंकरः उक्तवान् यत् G20 इत्यस्मिन् समयानुसारं तादृशाः
केचन राष्ट्रपतयः प्रधानमन्त्रिणः च सन्ति ये कतिपयैः कारणैः सहभागितां न कर्तुं निर्णयं कृतवन्तः। परं तादृशे प्रसंगे यः कश्चिदपि तस्य देशस्य प्रतिनिधिः भवति सः तदीय देशस्य स्थितिम् उपस्थापयति। Different points of time in G20, you know, there have been some presidents or prime ministers who, for whatever reason, have chosen not to come themselves. But, you know, that country and that country's position is obviously reflected by whoever is the representative on that occasion. G20 शिखर सम्मेलनाय इंदिरा गांधी इंटरनेशनल एयरपोर्ट इत्यत्र विमान पत्तने सुरक्षायाः विशेषाः प्रबन्धाः उपकल्पिताः सन्ति। G20 शिखर सम्मेलने सहभागितां कर्तुं आगम्यमानानां वैश्विक अतिथीनां सुरक्षायाः तेषां सुविधायाः च सर्वविधाः प्रयत्नाः कृताः सन्ति। प्रतिनिधीनां स्वागतार्थं विमानपत्तने G20 सम्मेलन सम्बद्धाः विज्ञापनपराः स्वागतप्रारूपाः स्थापिताः सन्ति। G20 इति शिखर सम्मेलनम् अवलम्ब्य दिल्ल्यां यातायाते केचन प्रतिबन्धाः स्थापिताः। दिल्ली प्रशासन द्वारा प्रसारितायाः सूचनायाः अनुसारेण सर्वप्रकारकाणि भारवाहक वाहनानि वाणिज्यिक वाहनानि लोकयानानि गुरुवासरस्य मध्यरात्रितः रविवासरं यावत् मथुरा मार्गं भैरव मार्गं पुराना किला इति मार्गं प्रगति मैदान इत्यत्र भूगत मार्गं प्रवेष्टुं प्रतिबद्धानि सन्ति। नवदिल्ली जनपदस्य पूर्णं क्षेत्रं नियन्त्रित क्षेत्ररूपेण घोषितम् अस्ति। तत्रैव आवश्यक वस्तूनि यथा दुग्धं शाकानि फलानि चिकित्सापूर्तिः इत्येताः सेवाः यथानुरूपं प्रवर्तयिष्यन्ते। उत्तरप्रदेशस्य घोसी विधानसभां समेत्य षड् राज्यानां सप्त विधानसभासनेषु उपनिर्वाचनीया मतगणना अद्य प्रातः 8 वादनात् आरप्स्यते। आहत्य चतुर्विंशति चरणेषु मतगणना भविष्यति अथ च मतगणनायै 70+ अधिकारिणः नियुक्ताः सन्ति। पश्चिम बंगालस्य धूपगुड़ी विधानसभासने त्रिपुरायाः धनपुर विधानसभासने बॉक्स नगर विधानसभासने च केरल राज्यस्य पुथुपल्ली विधानसभासने उत्तर प्रदेशस्य घोसी विधानसभासने उत्तराखण्डस्य बागेश्वर विधानसभासने झारखण्ड राज्यस्य च डुमरी विधानसभासने मतदानं सितंबर मासस्य 5 दिनांके सम्पन्नम् आसीत्। निर्वाचनायोगेन मतगणनायै सुरक्षोपायाः कृताः सन्ति। अवधातव्यं यत् एतेषु सप्तसु विधानसभासनेषु प्रवर्तमानं उपनिर्वाचनं समाह्वानरूपं परिकल्प्यते, यतः अनेकदलानां संयुतेः अर्थात् इंडिया संयुतेः अनन्तरं तावत् कस्यापि राज्यस्य एतत् प्रथमं निर्वाचनम् अस्ति। भारतस्य प्रसिद्ध टेनिस क्रीडकः रोहन बोपन्नाः अथ च ऑस्ट्रेलिया देशस्य मैथ्यू एब्डन इत्येतयोः युगलं यूएस ओपन प्रतियोगितायाः अन्त्यचक्रे स्थानम् अर्जितवत्। उपान्त्यचक्रे तावत् वरीयतायां षष्ठक्रम प्राप्तेन एतेन क्रीडक युगलेन फ्रांस देशस्य पुरुष युगलं 7-6-7-2 इति क्रीडामानांकैः पराभूतम्। पुनरेकवारं प्रमुखाः वार्ताः श्रूयन्ताम्। G20 शिखर सम्मेलने सहभागिता समाचरितुं वैश्विक नेतृणां नवदिल्ली आगमनं प्रवर्तमानम्। संयुक्त राज्य अमेरिकायाः राष्ट्रपतिं जो बाइडेन इत्येतं समेत्य अनेक देशानां शीर्षनेतारः नवदिल्लीं समायान्ति। G20 सम्मेलनाय सज्जिता दिल्ली, आयोजनस्थले भारत मण्डपम् इत्येतस्य भव्यतया सज्जता। राजधान्यां दिल्ल्यां स्थापिताः महात्मा गांधिनः चरखा इत्यस्य प्रारूपाः, भैरव मार्गे स्थापिताः भारतीय संगीत वाद्य यंत्र प्रदर्शन पराः प्रतिमाः। G20 शिखर सम्मेलनं ध्यात्वा नवदिल्ल्यां यातायाते प्रतिबन्धः प्रवर्तमानः। वस्तुवाहि वाहनानां सितंबर मासस्य 10 दिनांकं यावत् दिल्ल्यां प्रवेशः वर्जितः। अद्य प्रभृति 10 दिनांकं यावत् नवदिल्ली नियन्त्रित क्षेत्रत्वेन घोषिता। G20
G20 शिखर सम्मेलनाय डीडी न्यूज वाहिन्या कृतः विशेष प्रबंधः सम्मेलन स्थलात् सकल सूचनाः प्रसारयिष्यन्ति प्रवाही वार्ताः विश्वसनीय सूचनानां ज्ञानाय विश्लेषणाय प्रतिपलं अवलोकयन्तु भवन्तः डीडी न्यूज वाहिनी। उत्तर प्रदेश से घोसी जनपदं समेत्य षड् राज्यानां सप्त विधानसभासनेषु आयोजितानां उपनिर्वाचनानां मतगणना अद्य प्रातः अष्टवादनात् आरप्स्यते। तत्र स्थलेषु सुरक्षायाः सुदृढाः प्रबन्धाः प्रकल्पिताः सन्ति। अथ क्रीडा वार्तायां रोहन बोपन्ना मैथ्यू एब्डन इत्येतयोः युगलं यूएस ओपन इत्येतस्याः प्रतियोगितायाः निर्णायक चक्रे प्रविष्टम्। उपांत्य चक्रीये द्वन्द्वे फ्रांस युगलं सारल्येन पराभूतवत् युगलम्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।